चतुष्षष्टितमः सर्गः। दशरथदिष्टान्तः। वधमप्रतिरूपन्तु महर्षेस्तस्य राघवः विलपन्नेव धर्मात्मा कौसल्यां पुनरब्रवीत्। तदज्ञानान् महत्पापं कृत्वा सङ्कुलितेन्द्रियः एकस्त्वचिन्तयं बुद्ध्या कथन्नु सुकृतं भवेत्। ततस्तं घटमादाय पूर्णं परमवारिणा आश्रमे तमहं प्राप्य यथाख्यानपथं गतः। तत्राहं दुर्बलावन्धौ वृद्धावपरिणायकौ अपश्यन्तस्य पितरौ लूनपक्षाविवद्विजौ तन्निमित्ताभिरासीनो कथाभिरपरिक्रमौ तामाशां मत्कृते हीना उदासीनावनाथवत् शोकोपहतचित्तस्य भयसन्त्रस्तचेतनः तश्चाश्रमपदं गत्वा भूयः शोकमहङ्गतः पदशब्दं तु मे श्रुत्वा मुनिर्वाक्यमभाषत किञ्चिरायसि मे पुत्र पानीयं क्षिप्रमाणय यन्निमित्तमिदं तात सलिले क्रीडितं त्वया उत्कण्ठिता ते मातेयं प्रविश क्षिप्रमाश्रमं यद्व्यलीकं कृतं पुत्रमात्रा ते यदि वा मया न तन्मनसि कर्तव्यं त्वया तात तपस्विना गतिस्त्वमगतीनां च चक्षुस्त्वं हीनचक्षुषां समासक्तास्त्वयि प्राणः किं त्वेनो नाभिभाषसे मुनिमव्यक्तया वाचा तमहं सज्जमानया हीनव्यञ्जनया प्रेक्ष्य भीत इवाब्रवं मनसः कर्मचेष्टाभिरभिसंस्तभ्य वाग्बलम् आचचक्षे त्वहं तस्मै पुत्रव्यसनजं भयं क्षत्रियोऽहं दशरथो नाहं पुत्रो महात्मनः सज्जनावमतं दुःखमिदं प्राप्तं स्वकर्मजं भगवंश्चापहस्तोऽहं सरयूतीरमागतः जिगां सुश्वापदं कञ्चित् निपाने चागतं तत्र श्रुतो मया शब्दो जले कुम्भस्य पूर्यतः द्विपोऽयमिति मत्वायं बाणेनाभिहतो मया गत्वा नद्या सतस्तीरमपश्यमिषुणा हृदि विनिर्भिन्नं गतप्राणं शयानं भवितापसं ततस्तस्यैव वचनादुपेत्य परितप्यतः समया सहसा बाण उद्धृतो मर्मणस्तदा स चोद्धृतेन बाणेन सहसा स्वर्गमास्थितः भवन्तौ पितरौ शोचन्नधाविति विलप्य च अज्ञानाद्भवतः पुत्रः सहसाभिहतो मया शेषमेवं गते यत् स्यात् तत्प्रसीदतु मे मुनिः स तच्छ्रुत्वा वचः क्रूरं मयोक्तमघशंसिना नाशकत्तीव्रमाया समकर्तुं भगवान् मुनिः स बाष्पपूर्णनयनो निःश्वसंशोककर्षितः मामुवाच महातेजाहृताञ्जलिमुपस्थितं यद्येतदशुभं कर्म न त्वं मे कथये स्वयं फलेन्मूर्धा स्मते राजन् सद्यः शतसहस्रधा क्षत्रियेण वधो राजन् वानप्रस्थे विशेषतः ज्ञानपूर्वं कृतस्थानाच्चावयेदपि वज्रिणं सप्तधातु फलेन्मूर्धा मुनौ तपसि तिष्ठति ज्ञानाद्विसृजतः शस्त्रं तादृशे ब्रह्मवादिनि अज्ञानाध्यगतं यस्मादिदं तेनैव जीवसि अपि ह्यद्यकुलन्न स्यादिक्ष्वाकूणां कुतो भवान् नयनौ नृपतन्देशमिति मां चाभ्यभाषत अद्यतं द्रष्टुमिच्छावः पुत्रं पश्चिमदर्शनं रुधिरेणानुलिप्ताङ्गं प्रकीर्णाजिनवाससं शयानं भुवि निस्संज्ञं धर्मराजवशङ्गतम् अथाहमेकहस्तं देशं नीत्वातो वृषदुःखितौ अस्पर्श्यमहं पुत्रं तं मुनिं सह भार्यया तौ पुत्रमात्मनः स्पृष्ट्वा तमासाद्य तपस्विनौ निपेततुः शरीरेऽस्य पिता चास्येदमब्रवीत् नाभिवादयसे माद्या न च माम् अभिभाषसे किन्नु शेषेद्य भूमौ त्वं वत्स किं कुपितो ह्यसि न त्वहं ते प्रियः पुत्रमातरं पश्य धार्मिक किन्नु नालिङ्गसे पुत्र सुकुमारं वचो वद कस्य वा पररात्रेऽहं श्रोष्यामि हृदयङ्गमम् अधीयानस्य मधुरं शास्त्रं वान्याद्विशेषतः को मां सन्ध्यामुपास्यैव स्नात्वा हुतहुताशनः श्लाघयिष्यत्युपासीनः पुत्रशोकभयार्दितं कन्दमूलफलं हृत्वा को मां प्रियमिवातिथिं भोजयिष्यत्य कर्मण्यमप्रग्रहमनायकम् इमागन्धां च वृद्धां च मातरन्ते तपस्विनीं कथं वत्स भरिष्यामि कृपणां पुत्रगर्धिनी तिष्ठमामाकमः पुत्रयमस्य सदनं प्रति श्वो मया सह गन्तासि जनन्या समेधितः उभावपि च शोकार्थावनाथो कृपणौ वने क्षिप्रमेव गमिष्यावस्त्वया सह यमक्षयं
ततो वैवस्वतं दृष्ट्वा तं प्रवक्ष्यामि भारतीं क्षमतां धर्मराजो मे बिभ्रूयात् पितरावयं धातुमर्हति धर्मात्मा लोकपालो महायशाः ईदृशस्य ममाक्षय्यामेकामभयदक्षिणाम् अपापोऽसि यदा पुत्रनिहतः पापकर्मणा तेन सत्येन गच्छाशु ये लोकाः शस्त्रयोधिनां यां हि शूरा गतिं यान्ति सङ्ग्रामेष्वनिवर्तिनः हतास्त्वमभिमुखाः पुत्रगतिं तां परमां व्रज यां गतिं सकरश्यैभ्यो दिलीपो जनमेजयः नहुषो दुन्धुमारश्च प्राप्तास्तां गच्छ पुत्रक या गतिः सर्वसाधूनां स्वाध्यायतपसश्च या भूमिदस्या हिताग्नेरेकपत्नीव्रतस्य च गोसहस्रप्रदातॄणां गुरुसेवाभृतामपि दहेन्यासकृतां या च तां गतिं गच्छ पुत्रक न हि त्वस्मत्कुले जातो गच्छत्यकुशलां गतिं स तु यास्यति येन त्वन्निहतो मम बान्धवः एवं सकृपणं तत्र पर्यदेवयता सकृत् ततोऽस्मै कर्तुमुदकं प्रवृत्तसह भार्यया स तु दिव्येन रूपेण मुनिपुत्रस्वकर्मभिः स्वर्गमध्यारुहत्क्षिप्रं शक्रेण सह धर्मवित् आबभाषे च तौ वृद्धौ शक्रेण सह तापसः आश्वास्य च मुहूर्तं तु पितरौ वाक्यमब्रवीत् स्थानमस्मि महत्प्राप्तो भवतोः परिचारणात् भवन्तावपि च क्षिप्रं मम मूलमुपैष्यथः एवमुक्त्वा तु दिव्येन विमानेन वपुष्मता आरुरोह दिवं क्षिप्रं मुनिपुत्रो जितेन्द्रियः सकृत्वा तूदकन्तूर्णं तापसः सह भार्यया मामुवाच महातेजाः कृताञ्जलिमुपस्थितम् अद्येव जहि मां राजन्मरणेनास्ति मे व्यथा यच्छरेणैकपुत्रं मां त्वमकार्षीरपुत्रकं त्वया तु यदविज्ञानान्निहतो मे सुतशुचिः तेन त्वामभिशस्यामि सुदुःखमतिदारुणं पुत्रव्यसनजं दुःखं यदेतन्मम साम्प्रतम् एवं तं पुत्रशोकेन राजन् कालं गमिष्यसि अज्ञानात् हतो यस्मात् क्षत्रियेण त्वया मुनिः तस्मात् त्वान्नाविशत्याशु ब्रह्महत्या नराधिपा त्वामप्येतादृशो भावक्षिप्रमेव गमिष्यति जीवितान्तकरो घोरो दातारमिव दक्षिणा एव शापं मयि न्यस्य विलप्य करुणं बहु तितामारोप्य देहं तन्मिथुनं स्वर्गमभ्ययात् तदेतच्चिन्तयानेन स्मृतं पापं मया स्वयं तदा बाल्यात् कृतं देवी शब्दवेद्यनुकर्षिणा तस्यायं कर्मणा देवी विपाकः समुपस्थितः अपथ्यै सह सम्भुक्तो व्याधिरन्नरसो यथा तस्मान्मामागतं भद्रे तस्योदारस्य तद्वचः यदहं पुत्रशोकेन सन्त्यक्ष्याम्यद्य जीवितं चक्षुर्भ्यां त्वान्न पश्यामि कौसल्ये साधु मां स्पृश इत्युक्त्वा स रुदन्त्रस्तो भार्यामः च भूमिपः यमक्षयमनुप्राप्ता द्रक्ष्यन्ति न हि मानवाः यदि मां संस्पृशेद्रामः सकृदद्य लभेत वा धनं वा यौवराज्यं वा जीवेयन्ति मे मतिः एतन्मे सदृशं देवि यन्मया राघवे कृतं सदृशं तत्तु तस्यैव यदनेन कृतं मयि दुर्वृत्तमपि कः पुत्रं त्यजेत् भुवि विचक्षणः कश्च प्रव्राज्यमानो वा नासूयेत् पितरं सुतः चक्षुषा त्वान्न पश्यामि स्मृतिर्मम विलुप्यते दूता वैवस्वतस्यैते कौसल्ये त्वरयन्ति माम् अतस्तु किं दुःखतरं यदहं जीवितक्षये न हि पश्यामि धर्मज्ञं रामं सत्यपराक्रमं तस्यादर्शनचः शोकः सूतस्या प्रतिकर्मणः उच्छोषयति मे प्राणान् वारिस्तोकमिवातपः न ते मनुष्या देवास्ते ये चारुशुभकुण्डलं मुखं द्रक्ष्यन्ति रामस्य वर्षे पञ्चदशे पुनः पद्मपत्रे क्षणं शुभ्रो सन्दृष्टं चारुनासिकं धन्या द्रक्ष्यन्ति रामस्य ताराधिपनिभं मुखं सादृशं शारदस्येन्दोः फुल्लस्य कमलस्य च सुगन्धि मम रामस्य धन्या द्रक्ष्यन्ति तन्मुखं निवृत्तवनवासं तम् अयोध्यां पुनरागतं द्रक्ष्यन्ति सुखिनो रामं शक्रं मार्गगतं यथा कौसल्यचित्तमोहेन हृदयं सीदतीव मे वेदयेन च संयुक्ताः शब्दस्पर्शरसानहं चित्तनाशाद्विपद्यन्ते सर्वाण्येवेन्द्रियाणि मे
क्षीणस्नेहस्य दीपस्य संसक्ता रश्मयो यथा अयमात्मभवः शोको मामनाथमचेतसं संसादयति वेगेन यथा कूलन्नदीरयः हा राघव महाबाहो हा ममाया सनाशना हा पितृप्रियमे नाथ हाद्यक्वासि गतः हा कौसल्ये विनश्यामि हा सुमित्रे तपस्विनी हा नृशंसे ममामित्रे कैकेयी कुलपांसनि इति रामस्य मातुश्च सुमित्रायाश्च सन्निधौ राजा दशरथः शोचन् जीवितान्तमुपागमत् तथा तु दीनं कथयन् राधिपः प्रियस्य पुत्रस्य विवासनातुरः गतेऽर्धरात्रे वृषदुःखपीडितस्तदा जहौ प्राणमुदारदर्शनः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे दशरथदिष्टान्तो नाम चतुष्षष्टितमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।